ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಸಂಪತ್ತಿಗೆ ಭದ್ರತೆ ಇರುವುದು ತುಂಬಾ ಮುಖ್ಯ ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಭದ್ರಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಭದ್ರಲಕ್ಷ್ಮೀ ಸ್ತವಂ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ವ್ಯಾಪಾರದಲ್ಲಿ ನಷ್ಟವಾಗುವುದಿಲ್ಲ ದುಂದುವೆಚ್ಚಗಳು ಆಗುವುದಿಲ್ಲ ಸರ್ವ ಅಭೀಷ್ಟ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ ಕೆಲವರಿಗೆ ಎಷ್ಟು ಕಷ್ಟಪಟ್ಟರೂ ಹಣ ಸಂಪಾದನೆ ಮಾಡಲು ಕಷ್ಟವಾಗುತ್ತದೆ ಅಂತವರು ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ಕೇಳಿದರೆ ಹಣ ಸಂಪಾದನೆಯಾಗುತ್ತದೆ ಪ್ರತಿದಿನ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವವರು ಬೆಳಿಗ್ಗೆ ಸ್ನಾನ ಮಾಡಿದ ನಂತರ ಲಕ್ಷ್ಮಿತಾಯಿಗೆ ಅಗರ್ಬತ್ತಿ ಹಾಗೂ ದೀಪವನ್ನು ಹಚ್ಚಿ ತಾಯಿಯ ಎದುರಿಗೆ ಕೂತು ಕಣ್ಣು ಮುಚ್ಚಿ ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಈ ಮಂತ್ರವನ್ನು ಕೇಳಿ ಇವತ್ತಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಯಾರು ಸ್ಥಿತಪ್ರಜ್ಞರು ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳಲಾಗಿದೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोचते श्लोकद अर्थ हेगिते श्रीभगवन्तरे ಅರ್ಜುನನೆ ಮನುಷ್ಯನು ಮನಸ್ಸಿನೊಳಗಿನ ಎಲ್ಲ ವಾಸನೆಗಳನ್ನು ತೊರೆದು ಯಾವಾಗ ತನ್ನೊಳಗೆ ತಾನೇ ಸಂತುಷ್ಟನಾಗುವನೋ ಆಗ ಅವನು ಸ್ಥಿತಪ್ರಜ್ಞನೆಂದು ಕರೆಯಲ್ಪಡುತ್ತಾನೆ ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಶ್ರೀ ಭದ್ರಲಕ್ಷ್ಮಿ ತಾಯಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಸರ್ವಾಭೀಷ್ಟ ಫಲ ಪ್ರದೇತಿ ಸತತಂ ನಮಾಮಿ ಹೇ ದ್ವಾದಶ ಶ್ರೀ ಪದ್ಮ ಕಮಲಾ ಮುಕುಂದ ಮಹಿಷಿ ಲಕ್ಷ್ಮೀ ಶ್ರೀಲೋಕೇಶ್ವರಿ ಸರ್ವಾಭೀಷ್ಟ ಫಲ ಪ್ರದೇತಿ ಸತತಂ ನಮಾಮಿ ಹೇ ದ್ವಾದಶ श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द मुकुन्दमहिषी लक्ष्मि श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी श्री लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी श्री लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी श्री। लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा <mí> श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि हे द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी फल प्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्टफलप्रदेति सततम् नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी सर्वाभीष्ट फल प्रदेति सततं नमामि ये द्वादशा श्रीः पद्मा कमला मुकुन्द महिषी लक्ष्मी श्रीलोकेश्वरी